गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। एतावत्पर्यन्तं जातम् अलात नाम अलातमादाय तत्र यथा विकारादीनां प्रवेशः ऋजुवक्रादीनां प्रवेशो वा निर्गतिर्वा नास्ति तथा ज्ञानेऽपि नास्ति इति यत्र प्रदर्शितम्। अलातो नाम अङ्गारः। अलातो नाम अङ्गारः। अङ्गारस्य एवं भ्रमणं यदा क्रियते तर्हि सर्किल् इतिवत् भाति खलु। अङ्गारम् आदाय अथवा काष्ठविशेषम् आदाय किञ्चित् अर्धं तस्य दाहानन्तरम् अङ्गारः आगच्छति खलु, तदा एवं करोतु तत्र सर्किल् इतिवत् भाति खलु। एवञ्च तत्र वस्तुतः तत्र सर्किल् इत्यादिकम् अङ्गारे नास्ति, किन्तु अस्ति इति भाति। एवञ्च अविद्यमानमेव तत्र यथा भाति, अतः तत्र विकारस्य प्रवेशो वा निर्गतिर्वा नास्ति, तद्वत् ज्ञानेऽपि विकारस्य प्रवेशो वा निर्गतिर्वा नास्ति इति गतसूत्रे प्रतिपादितम्। तद्विषये एव चर्चा चलति इतोपि। न ततोऽन्यत्र निस्पन्दात् न विज्ञानं विशन्ति ते न निर्गतास्ते विज्ञानात् द्रव्यत्वाभावयोगतः। कार्यकारणताभावाद् यतो चिन्त्याः सदैव ते द्रव्यस्य हेतुः स्यात् अन्यदन्यस्य चैव हि। भो तावत्पर्यन्तं नास्ति, इतः प्रभु विज्ञाने स्पन्दमाने वै नाभासा अन्यतो भुवः न ततोऽन्यत्र निस्पन्दात् न विज्ञानं विशन्ति ते न निर्गतास्ते विज्ञानात् द्रव्यत्वाभावयोगतः कार्यकारणताभावाद् यतो चिन्त्या सदैव ते। श्लोकद्वयं मिलित्वा अत्र अर्थः उच्यते आचार्यैः। तत्र प्रथमश्लोकस्य भाष्ये व्याख्यानं नास्ति, अतः अत्र आनन्दगिरीये द्रष्टव्यम्। अत्र पश्यतु किमस्ति। विज्ञाने स्पन्दमाने वै नाभासा अन्यतो भुवः न ततोऽन्यत्र निस्पन्दात् न विज्ञानं विशन्ति ते। इदानीं ज्ञानं जायते वा न वा, नाम जात्याद्याभासाः ज्ञाने सम्भवन्ति वा न वा इति विचारः सद्यः चलति। यथा अलाते ऋजुवक्रादिविक्रियाः न भवन्ति आभासमात्राः, एवं प्रकृतेऽपि उत्पत्तिः विनाशः इत्यादि आभासमात्रमेव ज्ञाने इदं सर्वं न भवति इति तु वक्तव्यम्। तत्र उच्यते विज्ञाने स्पन्दमाने वै
यथा कथञ्चित् विज्ञाने स्पन्दमाने नाम विज्ञानं स्पन्दते इतिवत् भाति नाम यथा यदा घटज्ञानं पटज्ञानं कुड्यज्ञानम् इति प्रतिविषयम् अज्ञानं चलति इतिवत् दृश्यते नाम एवं चिन्तयामः इदानीं घटे ज्ञानमस्ति तद् ज्ञानं अनन्तरं पटं यदा पश्यति पुरुषः तदा पटे गच्छति ज्ञानं तदनन्तरं पटं त्यक्त्वा कुड्यं यदा पश्यति तदा कुड्ये गच्छति तद् ज्ञानम् इति स्पन्दमानं भाति स्पन्दमानत्वेन नाम तथा स्पन्दमानत्वेन व्यवहारमादाय अत्र केवलम् उक्तं स्पन्दमाने विज्ञाने इति भवतु विज्ञाने स्पन्दमाने वै नाभासा अन्यतो भुवः अन्यत्र उत्पन्नाः आभासाः जात्यादयः अत्र प्रविशन्ति वा अथवा नाम एवम् अत्र चर्चा एवं चलति विज्ञानं चलति स्पन्दमाने विज्ञाने अन्यत्र उत्पन्नानाम् आगतिरस्ति वा अथवा इदं निश्चलमस्ति निश्चले अस्मिन् अन्यत्र उत्पन्नानां प्रवेशः अस्ति वा इति शङ्का उभयथापि नास्ति इति यतः तेषाम् अवस्तुत्वादेव अवस्तुत्वात् स्पन्दमाने वा निश्चले वा विज्ञाने तेषां प्रवेशो वा निर्गतिर्वा उभयमपि नास्ति यथा अलाते ऋजुवक्रादीनां गतिर्वा आगतिर्वा न भवति तथा इति अत्र अयम् अस्य अभिप्रायः तदेव अत्र व्याख्याने अस्ति पश्यतु तुल्यत्वं साधर्म्येन उत्तरश्लोकेन समाधयति अलातस्य एवं विज्ञानस्य उभयोः तुल्यत्वं पूर्वं प्रतिज्ञातं तद् अनेन स्पष्टीक्रियते न हि तस्मिन् विज्ञाने यथा कथञ्चित् चलनवति ततोऽन्यस्मात् कस्माच्चिद् आगत्य जन्माद्याभासाः तत्र भवितुमर्हन्ति तथा प्रथाभावात् नाम अन्यतः आगत्य स्पन्दमाने विज्ञाने प्रविशन्ति इति वक्तुं न शक्यते तथा प्रथाभावात् तथा प्रतीतेरभावात् अन्यत्र विद्यमानानां जात्याद्याभासानाम् अत्र प्रवेशः इति प्रतीत्यभावात् न तस्मात् विज्ञानात् अचलतया अवस्थितात् अन्यत्र आभासाः भवितुम् उत्साहन्ते प्रतीत्यभावस्य तुल्यत्वात् न तदेव विज्ञानं प्रविशन्ति भवतु अत्र नास्ति अन्य इतो निर्गताः अन्यत्र तिष्ठन्ति इति वा भवतु इत्येतत् तथापि वक्तुं न शक्यते तथापि प्रतीत्यभावस्य तुल्यत्वात् अततो गत्वा किमुच्यते अतो न ततोऽन्यत्र निस्पन्दात् विज्ञानं न विशन्ति ते तेषां विज्ञाने प्रवेशो वा निर्गतिर्वा किमपि नास्ति यथा अलाते ऋजुवक्रादीनां प्रवेशो वा गतिर्वा यथा नास्ति तथा तेषां वस्तुत्वाभावादेव इदानीं भाष्यं पठन्तु कथं तुल्यत्वम् इत्याह अलातेन समानं सर्वं विज्ञानस्य सर्वम् अलातेन सममेव वर्तते तत्र सदा अचलत्वं तु विज्ञानस्य विशेषः अलातस्य कथञ्चिद्वा इतस्ततः गमनं स्यात् उपाधिवशात् किन्तु विज्ञानस्य तु सदैव नाम यथा कथञ्चिदपि चलनं नास्ति सर्वदा अचलत्वमेव इति विशेषः इतरत् सर्वमपि सर्वं समानमस्ति विज्ञान अलातयोः जात्याद्याभासाः विज्ञाने अचले किं कृताः इत्यतः कार्यकारणताभावात् जन्यजनकत्व अनुपपत्तेः अभावरूपत्वात् अचिन्त्यास्ते यतः सदैव भवतु यदि जात्यादीनां प्रवेशः अत्र वक्तव्यः नाम विज्ञानं जायते इति यदि वक्तव्यं तर्हि नाम जन्मादीनां विकाराणां
कथञ्चित् कार्यकारणभावादिना सत्वं वक्तव्यं नाम मृद्घटयोः कार्यकारणभावं भावम् उक्त्वा कार्यकारणभावेन उत्पन्नः घटः अस्ति इति वक्तुं शक्यते। तद्वत् जात्यादीनामपि कार्यकारणभावेन किञ्चित् अस्तित्वं प्रतिपादनीयं, किन्तु अत्र तथा अस्तित्वं प्रतिपादयितुं न शक्यते, कार्यकारणभाव अनुपपत्तेः। अत्र जात्यादीनां सत्वं वक्तुं न शक्यते इत्यभिप्रायः। अत एव ते अचिन्त्याः सदैव सदैव अचिन्त्याः अविद्यमानाः इत्यभिप्रायः। यथा असत्सु ऋज्वाद्याभासेषु ऋज्वादिबुद्धिः ऋज्वादिबुद्धिः दृष्टा अलातमात्रे, तथा असत्स्वेव जात्यादिषु विज्ञानमात्रे जात्यादिबुद्धिः मृषैव इति समुदायार्थः। श्लोकद्वयं मिलित्वा तात्पर्यं किमस्ति इति अत्र प्रतिपादयन्ति। यथा असत्सु ऋज्वाद्याभासेषु ऋजुवक्राद्याभासाः अलाते यथा अविद्यमानाः अपि केवलं भान्ति, भानमात्रं भवति, सर्किल् वा दीर्घाकारो वा अलाते नास्ति, नास्ति चेदपि तथा भाति केवलम्। एवमेव प्रकृतेपि जात्याद्याभासाः असन्तः वस्तुतः नैव सन्ति, तथापि तेषां बुद्धिमात्रम् आरोप्यते विज्ञाने। अतः इदं मिथ्याज्ञानमात्रम् इति ज्ञातव्यं। यथा अलाते ऋजुवक्रादिज्ञानं मिथ्याज्ञानम्, एवं विज्ञानेपि जात्यादिज्ञानमपि मिथ्याज्ञानमेव। एवं च विज्ञानं जायते नश्यति इत्यादिकं नैव वक्तव्यं। विज्ञानं न जायते न नश्यति, तत्र घटादि सम्बन्धमात्र नाशः भवति। घटज्ञानं जातं घटज्ञानं नष्टम् इत्यादि व्यवहारः घटाकार वृत्तिमादाय वा अथवा चैतन्येन घटसम्बन्धमादाय वा वक्तव्यं। घटसम्बन्धः नष्टः चैतन्येन सह इत्येतावन्मात्रेण घटज्ञानं नष्टम् इति व्यवह्रियते। किन्तु वस्तुतः विज्ञाने जात्यादिकं किमपि नास्ति। भवतु, अग्रे गच्छामः। द्रव्यं द्रव्यस्य हेतु स्यात् अन्यदन्यस्य चैव हि द्रव्यत्वम् अन्यथाभावः अन्यथाभावो वा धर्माणां नोत्पद्यते। अजमेकम् आत्मतत्त्वम् इति स्थितं तत्र यैरपि कार्यकारणभावः कल्प्यते तेषां द्रव्यं द्रव्यस्य अन्यस्य अन्यद्धेतुः कारणं स्यात् न तु तस्यैव तत्। आत्मा अजमिति स्थितम्। अत्र केचन कार्यकारणभावादिकं कल्पयन्ति। एतादृशे अजस्वरूपे निर्विकारे आत्मनि कार्यकारणभावादिकं केचन कल्पयन्ति। तेषां मते अयं क्लेशः स्यादेव। इदानीं कथं वक्तव्यं कार्यकारणभावः इत्युक्तौ द्रव्यम् अन्यस्य कारणम् इति वक्तव्यं। नाम तेषु नाम नैयायिकैः परिगणितेषु द्रव्यगुणगर्भसामान्यविशेषसमवायाभावेषु द्रव्यस्यैव स्वातन्त्र्येण जनकत्वं दृश्यते खलु। स्वातन्त्र्येण नाम गुणादिकं यथा द्रव्यमाश्रित्य जनकं स्यात् तथा न दृश्यते। नाम यत्किञ्चित् आधारः भवतु नाम, किन्तु गुणादीनां यथा द्रव्यपारतन्त्र्यमस्ति तथा द्रव्यस्य पारतन्त्र्यं न दृष्टम्। अतः स्वातन्त्र्येण हेतुत्वं कस्य प्रसिद्धम् इत्युक्तौ द्रव्याणामेव प्रसिद्धं। तदेव अत्र उच्यते। द्रव्यं द्रव्यस्य हेतु स्यात् अन्यदन्यस्य चैव हि। द्रव्यं द्रव्यान्तरस्य हेतु स्यात्, अन्यदेव अन्यस्य कारणं भवति। स्वस्यैव स्वयं कारणमिति वक्तुं न शक्यते खलु। द्रव्यं द्रव्यस्य अन्यस्य अन्यद्धेतुः कारणं स्यात् न तु तस्यैव तत्। नापि अद्रव्यं कस्यचित् कारणं स्वतन्त्रं दृष्टं लोके। अद्रव्यं कस्यचित् स्वातन्त्र्येण कारणं भवति इति न दृष्टं लोके। न च
द्रव्यत्वं धर्माणाम् आत्मनाम् उपपद्यते अन्यत्वं वा कुतश्चित् येन अस्य कारणत्वं कार्यत्वं वा प्रतिपद्येत भवतु। अत्र कार्यकारणभावार्थं किमपेक्षते? द्रव्यत्वम् अपेक्षते, अन्यत्वं च अपेक्षते। नाम आत्मा विज्ञानं स्वापेक्षया भिन्नानां धर्माणां जीवात्मनां कारणम् इति वक्तव्यम्। तदर्थं विज्ञाने द्रव्यत्वं वक्तव्यम्। आत्मनां नाम धर्माणाम् आत्मनां विज्ञानापेक्षया भिन्नत्वं वक्तव्यम्। विज्ञानापेक्षया भिन्नाः आत्मानः विज्ञानेन जायन्ते इति वक्तव्यम्। किन्तु तथा अन्यत्वं वा द्रव्यत्वं वा तत्र कल्पयितुं न शक्यते। अशक्यत्वादेव अत्र कार्यकारणभावो नास्ति। स्वतः विज्ञानव्यतिरिक्ताः न सन्ति आत्मानः, द्रव्यत्ववन्तो वा न सन्ति। विज्ञानेऽपि द्रव्यत्वं नास्ति, अतः अत्र न कार्यकारणभावः, लोकप्रसिद्धः कार्यकारणभावः अत्र वक्तुं न शक्यते। न च द्रव्यत्वं धर्माणाम् आत्मनाम् उपपद्यते अन्यत्वं वा कुतश्चित् कुतश्चित् येन अस्य कारणत्वं कार्यत्वं वा प्रतिपद्येत। अतः अद्रव्यत्वात् अनन्यत्वात् च न कस्यचित् कार्यं कारणं वा आत्मा। अन्ततो गत्वा किमस्ति? आत्मा कस्यचिदपि कारणं न भवति, कार्यमपि न भवति इति स्थितं भवतु। अग्रे गच्छामः। एवं न चित्तजा धर्माः चित्तं वापि न धर्मजम् एवं हेतुफला जातिं प्रविशन्ति मनीषिणः। हेतुफला जातिं प्रविशन्ति मनीषिणः। एवं यथोक्तेभ्यः हेतुभ्यः आत्मविज्ञानस्वरूपमेव चित्तं, न चित्तजाः बाह्यधर्माः न चित्तजाः बाह्यधर्म बाह्यधर्माः तत्र न चित्तजाः बाह्यधर्माः नापि बाह्यधर्मजं चित्तं विज्ञानस्वरूप आभासमात्रत्वात् सर्वधर्माणां भवति। इदानीं पूर्वमुक्तं खलु सर्वे धर्माः चित्तजाः भवन्ति इति। चित्तं नाम विज्ञानं। वस्तुतः चित्तं नाम आत्मव्यतिरिक्तं नास्ति, अतः तत् प्रथमतः निष्कासनीयम्। आत्मैव चित्तम् इति वक्तव्यं। तदेव अत्र वदन्ति। एवं यथोक्तेभ्यः हेतुभ्यः आत्मविज्ञानस्वरूपमेव चित्तम् इति प्रथमतः निर्णीतं। तदनन्तरं किमुच्यते? इदं चित्तं इति निश्चित्य न चित्तजाः बाह्यधर्माः चित्तात् न जायन्ते, नापि बाह्यधर्मजं चित्तं बाह्यधर्मेण चित्तं जायते इत्यपि नास्ति। तर्हि किमस्ति इत्युक्तौ किमपि केनापि न जायते इत्येव सिद्धम्, अजातिरेव सिद्धा। विज्ञानस्वरूप आभासमात्रत्वात् सर्वधर्माणाम् एवञ्च न हेतोः फलं जायते नापि फलात् हेतुः इति हेतुफलयोः अजातिं हेतुफला जातिं प्रविशन्ति अध्यवस्यन्ति। हेतुः फलान् न जायते, फलं हेतोः न जायते। परस्परसम्भूतत्वं नैव वर्तते। पूर्वं तदेव उक्तं खलु, परस्परसम्भूतत्वम् उक्तं हेतुफलयोः। नाम धर्माधर्मयोः शरीरजनकत्वं नास्ति, तयोः शरीरजन्यत्वमपि नास्ति इति अत्र निर्णयः क्रियते। एवञ्च एतादृशरीत्या हेतुफलाजातिमेव मनीषिणः वेदान्तविदः अध्यवस्यन्ति, निश्चयं कुर्वन्ति। आत्मनि हेतुफलयोः अभावमेव प्रतिपद्यन्ते ब्रह्मविदः इत्यर्थः। अग्रे गम्यते। यावद्धेतुफलावेशः तावद्धेतुफलोद्भवः, क्षीणे हेतुफलावेशे नास्ति हेतुफलोद्भवः। यावद्धेतुफलावेशः। ये पुनः हेतुफलयोः अभिनिविष्टाः तेषां किं स्यात् इत्युच्यते। भवतु हेतुफलयोः
हेतुफलाभावः उक्तः खलु पूर्वश्लोके। हेतुजन्यत्वं फलस्य वा फलजनकत्वं न फलजन्यत्वं हेतोर्वा नाम परस्परजन्यजनकभावो वा एकस्मात् अपरं जायते इति वा किमपि नास्ति, हेतुफला जातिरेव निर्णीयते इत्युक्तं खलु। भवतु हेतुफला जातिर्भवत्येव इत्यङ्गीकारे कः क्लेशः? हेतु हेतुफलयोः जातिः स्यादेव इति केषाम् अभिनिवेशः भवति चेत् किं भवति, किं स्यात् इति अत्र चिन्त्यते। हेतुः नाम कः? धर्माधर्माख्यः। तदेव उच्यते धर्माधर्माख्यस्य हेतोः अहङ्कर्ता मम धर्माधर्मौ तत्फलं कालान्तरे क्वचित् प्राणिनिकाये जातो भोक्ष्ये इति यावद्धेतुफलयोः आवेशः हेतुफलाग्रहः आत्मनि आत्मन्यध्यारोपणं तत् इत्यर्थः। हेतुफलाग्रहो हेतुफलावेशो नाम कः? यावद्धेतुफलावेशः इत्यस्य कः अभिप्रायः इत्युक्तौ आ, हेतुः नाम धर्माधर्माख्यं नाम धर्माधर्माख्यमेव हेतुः आ, इति उच्यते खलु। धर्माधर्मौ हेतुत्वेन अत्र व्यवह्रियन्ते। भवतु अनयोः धर्माधर्मयोः आ, नाम एतौ धर्माधर्मौ ममैव मत्सम्बन्धिनावेव धर्माधर्मौ आ, अनयोश्च यत् फलम् अग्रिमे जन्मान्तरे भविष्यति तदा शरीरान्तरं स्वीकृत्य अस्य फलम् अस्य फलम् अनुभवामि। भवतु इदानीम् अनेन शरीरेण धर्मो वा अधर्मो वा मया कृतः, उभावपि मत्सम्बन्धिनावेव मत्सम्बन्धित्वादेव अस्य फलं धर्माधर्मयोः पुण्यपापयोः फलं सुखं दुःखं वा अग्रिमे जन्मनि प्राणिनिकाये नाम शरीरान्तरे अनुभवामि इति यावत्पर्यन्तम् आग्रहः एवम् अभिनिवेशः यावत्पर्यन्तं वर्तते तावत्पर्यन्तम् अवश्यं तद्भवत्येव नाम हेतुफलयोः सत्वं स्यादेव तावत्पर्यन्तम् इत्यभिप्रायः। अवगतं खलु? यावत्पर्यन्तं धर्माधर्मयोः अस्तित्वम् अयं बलाद् अङ्गीकरोति आत्मनि अध्यारोपयति तावत्पर्यन्तं धर्माधर्मकार्यम् अत्र चलत्येव। यदा तु तत् क्षीणं भवति एतादृश अभिनिवेशक्षयः यदा भवति तदा तु धर्माधर्मावपि न भवतः आत्मनि अध्यारोपाभावात् न भवतः। तदेव अत्र उच्यते यावत्पर्यन्तम् एतादृश अध्यारोपणं भवति तावत् हेतुफलयोः उद्भवः धर्माधर्मयोः तत्फलस्य च अनुच्छेदेन प्रवृत्तिः तावत्पर्यन्तं भवति यावत्पर्यन्तं धर्माधर्माग्रहः न नष्टः। यदा पुनः मन्त्रौषधिवीर्येण ग्रहावेशः यथोक्त अद्वैतदर्शनेन आम् अविद्योद्भूत अविद्योद्भूत हेतुफलावेशः अपनीतः भवति तदा तस्मिन् क्षीणे नास्ति तद्धेतुफलोद्भवः। एवं किं जातम्? इदानीं कस्यचित् ग्रहावेशो जातः। ग्रहावेशो नाम भूतावेशः इदमुच्यते खलु। नाम केषाञ्चन एवं भवति अन्तः भूतस्य प्रवेशः भवति। इदानीं न दृश्यते, पूर्वकाले अतीव दृश्यते स्म। किञ्च आख्यायिकास्वपि बृहदारण्याख्यायिकासु बहुत्र उपलभ्यते ग्रहावेशविषये। भवतु कस्यचित् ग्रहावेशः जातः। ग्रहावेशस्य मन्त्रौषधिवीर्येण अपनयः भवति नाम आविष्टः ग्रहः भूतः निर्गच्छति मन्त्रौषधिवीर्यात्। एवमेव अत्र किं भवति? कथञ्चित् केनचित् कारणेन अद्वैतदर्शनेन प्रकृते किमस्ति?
अविद्योद्भूत हेतुफलावेशः जातः जीवस्य अविद्यात् जातः यः हेतुफलावेशः तादृश हेतुफलावेशः जीवस्य वर्तते सद्यः अस्य आविद्यक हेतुफलावेशस्य निवृत्तिः कथं स्यात् इत्युक्तौ मन्त्रौषधिवीर्येण ग्रहनिवृत्तिवत् अत्र अद्वैतदर्शनमात्रेण आविद्यकः हेतुफलावेशः निवृत्तो भवति एवं निवृत्ते सति हेतुफलोद्भवः न भवति हेतुर्वा फलं वा नैव उत्पद्यते तदेव पश्यतु यावद्धेतुफलावेशः तावद्धेतुफलोद्भवः क्षीणे हेतुफलावेशे नास्ति हेतुफलोद्भवः इति अवगतमित्येव मन्ये अग्रे गच्छामि संशयः अस्ति वा भवतु अग्रे गच्छामि यावद्धेतुफलावेशः संसारस्तावदाहितः क्षीणे हेतुफलावेशे संसारं न प्रपद्यते भवतु अत्रैव इदानीं शङ्का भवतु मम हेतुफलोद्भवः स्यात् स्यात् चेत् कः क्लेशः तेन किं स्यात् इत्यत्र तत्र उच्यते यदि हेतुफलोद्भवः तदा को दोषः इत्युच्यते हेतुफलोद्भवः वर्तते चेत् कः क्लेशः चेत् यावत् सम्यक् दर्शनेन हेतुफलावेशः न निवर्तते अक्षीणः संसारस्तावदायातः आयातो नाम दीर्घः विस्तृतः इत्युच्यते विस्तरेण संसारः इतोपि विस्तृतः भवति अवगतम् यावत्पर्यन्तं हेतुफलोद्भवः भवति तावत्पर्यन्तं संसारः अविच्छेदेन प्रवर्तते क्षीणे पुनः हेतुफलावेशे संसारं न प्रपद्यते कारणाभावात् नाम हेतुफलोद्भवः नास्ति चेत् संसारोऽपि न भवति यतः धर्माधर्मादिकं दृष्ट्वा एव संसारो नाम कः सुखदुःखाद्यनुभवः सुखदुःखाद्यनुभवः कदा आगच्छति धर्माधर्मवशात् यदि धर्माधर्मादिकमेव मयि नास्ति इति स्थितिरागता तर्हि धर्माधर्मयोरेव अभावात् तत् कार्ययोः सुखदुःखयोः कथं प्रवेशः स्यात् आत्मनि नैव भवति खलु अतः धर्माधर्मोद्भवाभावे संसारोऽपि न भविष्यति ननु अजात् आत्मनः अन्यन्नास्त्येव तत् कथं हेतुफलयोः संसारस्य च उत्पत्तिविनाशो उच्येते शृणु भवतु एतावत्पर्यन्तं किं सञ्जातं नाम हेतुफलयोः यावत्पर्यन्तं हेतुफलावेशः तावत्पर्यन्तं हेतुफलोद्भवः यावत्पर्यन्तं हेतुफलोद्भवः तावत्पर्यन्तं संसारस्य अनुवृत्तिः यदा तु हेतुफलावेशे नष्टे हेतुफलोद्भवोऽपि निवृत्तः तदा संसारोऽपि क्षीणो भविष्यति इत्युक्तं खलु इदानीम् अनेन कार्यकारणभावः उक्तः भवति नाम हेतुफलावेशः नाम आत्मनि हेतुफलदृष्ट्यारोपः कारणं कस्य कारणं हेतुफलोद्भवस्य कारणं हेतुफलोद्भवस्तु संसारस्य कारणम् इत्युक्तं भवति अन्वयव्यतिरेकाभ्याम् एतावत्पर्यन्तं यदुक्तम् अत्र संशयः आगच्छति आत्मव्यतिरिक्तं किमपि नास्ति खलु किमपि नास्ति चेत् अत्र हेतुफलादीनाम् उत्पत्तिर्वा विनाशो वा कथं वक्तुं शक्यते न सम्भवति खलु इति प्रश्ने तत्र उत्तरं वदति आचार्यः किमिति संवृत्त्या जायते सर्वं शाश्वतं नास्ति तेन वै सद्भावेन ह्यजं सर्वम् उच्छेदस्तेन नास्ति वै शृणु संवृत्त्या इत्युक्तं संवृत्त्या इदं सर्वं वर्तते इति भवतु संवृत्तिर्नाम का इत्युक्तौ तत्र उच्यते संवरणं संवृत्तिः अविद्याविषयः लौकिकः व्यवहारः भवतु संवृत्तिः नाम का इत्युक्तौ अविद्या इति वा वक्तुं शक्यते अथवा अविद्याविषयः यः लौकिकः व्यवहारः अनेन लौकिकव्यवहारेण इत्यर्थः संवृत्त्या इत्यस्य संवृत्त्या नाम लौकिकव्यवहारेण सर्वं जायते नाम एतेषां सर्वेषामपि जन्म लौकिकव्यवहारानुगुणं नाम व्यावहारिकमेव
न तु वास्तवं जन्म। एतेषां हेतुफलादीनां यत् जन्म उक्तं तत् सर्वं व्यावहारिकं न तु पारमार्थिकम् इत्यभिप्रायः। नाम संवृत्तिः इत्यस्य कल्पितत्वे पर्यवसानं। संवृत्तिः नाम कल्पितम् इति। संवृत्त्या अज्ञानेन अविद्यया इत्यर्थः फलः भवति। अत्र पश्यन्तु। एवञ्च संवृत्त्या जायते सर्वम्। व्यवहारमात्रतया सर्वमपि जायते। तेन अविद्याविषये शाश्वतं नित्यं नास्ति वै। एवञ्च सर्वं केवलं संवृत्तिमात्रादेव जायते इति यतः अत एव अविद्याविषयः कोऽपि नित्यो न भविष्यति। अविद्याविषये नित्यं किमपि न भविष्यति इति। शाश्वतं किमपि न भविष्यति। नास्ति वै। अतः उत्पत्तिविनाशलक्षणः संस्कारः आयतः इत्युच्यते। व्यवहारदृष्ट्या तु आ, संसारः आयतः दीर्घः वर्तते इत्युच्यते। परमार्थसद्भावेन तु अजं सर्वम् आत्मैव यस्मात् सर्वमपि अजमेव परमार्थदृष्ट्या। तत्र आत्मव्यतिरिक्ततया संसारो वा हेतुफलयोः सत्वं वा किमपि नास्ति। सर्वमपि अजम् आत्मैव परमार्थदशायाम्। अतः जात्यभाव जात्यभावाद् जात्यभावात् उच्छेदः तेन नास्ति वै कस्यचित् हेतुफलादेः। एवञ्च पारमार्थिकरीत्या यदि पश्यामः तर्हि सर्वम् अजमेव इति कृत्वा अजव्यतिरिक्ततया किमपि नास्ति इति कृत्वा हेतुफलादीनाम् उत्पत्तिर्वा उच्छेदो वा किमपि नास्ति। व्यावहारिकदृष्ट्या पश्यामश्चेत् कथञ्चित् तेषाम् उत्पत्तिरस्ति इति कृत्वा उच्छेदविषयेपि विचारः कर्तव्यः। संसारः आगतः कथञ्चित् व्यवहारदृष्ट्या। अतः व्यवहारदृष्ट्यैव तेषां विनाशोऽपि वक्तव्यः। परमार्थदृष्ट्या तु तेषाम् उत्पत्तिर्नास्ति, उत्पत्त्यभावात् उच्छेदोऽपि नास्ति इत्येव पर्यवस्यते। भवतु। अग्रिमं श्लोकम्। धर्मा ये इति जायन्ते जायन्ते ते न जायन्ते ने तत् जायन्ते ते न तत्त्वतः जन्म मायोपमं तेषां सा च माया न विद्यते इति। धर्माः इत्युक्तौ आत्मानः इति पूर्वम् एतावत्पर्यन्तं प्रतिपादितं खलु तदेव वदन्ति। किञ्च इतरेपि बाह्यधर्माः अपि केचन स्वीकर्तुं शक्यन्ते। येऽपि आत्मानः अन्ये च धर्माः जायन्ते इति कल्प्यन्ते लौकिकाः ते इत्येवं प्रकाराः यथोक्ताः संवृत्तिनिर्देशतः। नाम संवृत्त्यैव धर्माः जायन्ते न ते तत्त्वतः परमार्थतः जायन्ते इत्यभिप्रायः। तत्र पश्यतु। धर्मा ये इति जायन्ते लौकिकानां विषये ते न तत्त्वतः जायन्ते किन्तु संवृत्त्या जायन्ते। व्यवहारमात्रादेव तेषां जातिः व्यावहारिकी एव तेषां जातिः। परमार्थतस्तु तेषां जातिर्नास्ति। केषां जातिर्नास्ति? धर्माणां। नाम आत्मनां वा भवतु इतरेषां लौकिकधर्माणां वा भवतु तत्त्वतः जातिर्नास्ति। यत्पुनः तत्संवृत्त्या जन्म तेषां धर्माणां यथोक्तानां यथा मायया जन्म तथा तन्मायोपमं प्रत्येतव्यम्। नाम लोके ऐन्द्रजालिकः मायया यं कमपि विषयम् उत्पादयिष्यति खलु। एवञ्च तत्र मायिकस्य पदार्थस्य उत्पत्तिः यादृशी तादृशी एव उत्पत्तिः लौकिकधर्माणामपि। नाम लौकिकधर्माणाम् उत्पत्तिः कीदृशी इति ज्ञातव्या। मायोपमा इति ज्ञातव्या। नाम एतेषां जन्म मायोपमं वर्तते इति ज्ञातव्यम्। भवतु। माया नाम कश्चन पदार्थान्तरं वा इत्युक्तौ न। माया न विद्यते सा च माया न विद्यते या न भवति सा माया इत्युच्यते। माया नाम वस्तु तर्हि नैवं सा च माया न विद्यते।
माया इति अविद्यमानस्य आख्या इत्यभिप्रायः। अविद्यमानमेव माया इति वदन्ति लौकिकाः। अतः विद्यमानः अन्यः नूतनः पदार्थः इति कोऽपि नास्ति भवतु। यथा यथा मायामयात् बीजात् जायते तन्मयोऽङ्कुरः नासौ नित्यः न चोच्छेदि तद्धर्मेषु तद्धर्मेषु योजना तद्वद्धर्मेषु योजना इति भवति। स्पष्टमस्ति। श्लोकं दृष्ट्वा एव ज्ञातुं शक्यते। यथा मायामयात् बीजात् किञ्चित् उत्पद्यते इति स्वीकरोतु। मायामयमेव भवति। तत् मायामयात् बीजात् उत्पन्नं चेत् तन् मायामयमेव भवति। मायामयत्वादेव नासु मायामय बीजात् उत्पन्नः अयं नित्यो भवति न वा उच्छेदेपि भवति। तेषां नित्यत्वमपि नास्ति, उच्छेदि धर्मत्वं नाशोऽपि नास्ति इति तद्वत् धर्मेषु योजना, तद्वत् आत्मधर्मेषु योजना। तदेव पश्यतु कथं मायोपम तेषां धर्माणां जन्म इत्याह। यथा मायामयात् आम्रबीजात् जायते तन्मयः मायामयः अंकुरः नासौ अंकुरः नित्यः न चोच्छेदी विनाशी वा अभूतत्वादेव धर्मेषु जन्मनाशादि योजना इत्यु जन्म योजना युक्तिः न तु परमार्थतः धर्माणां जन्मनाशो वा युज्यते। तेषाम् उत्पत्ति विनाशादिकं मायामयं वस्तुतः किमपि नास्ति इत्येव अभिप्रायः भवति। अनन्तरं पश्यामि। यत्र वर्णा न वर्तन्ते विवेकस्तत्र नोच्यते यथा स्वप्ने द्वयाभासं भवति तथा नाजेषु सर्वधर्मेषु शाश्वताभिधाः यत्र वर्णा न वर्तन्ते विवेकस्तत्र नोच्यते। शाश्वताभिधाः इत्येव वक्तव्यं भवति। अत्र किमस्ति? अस्यैव विशेषः किञ्चित् उच्यते। परमार्थतस्तु आत्मसु अजेषु नित्यैकरस विज्ञप्ति मात्र सत्ताकेषु शाश्वतः अशाश्वतः इति वा नाभिधाः नाभिधानं प्रवर्तते इत्यर्थः। आत्मा कीदृशः वर्तते? ज्ञानैकरसः वर्तते। तदेव नित्यस्य एकरसस्य विज्ञप्ति मात्रस्य अस्य आत्मनः शाश्वत अशाश्वतादि व्यवहारः नैव भविष्यति। अयम् आत्मा शाश्वतो वा अशाश्वतो वा इति विचारः एव नास्ति। उभय शब्द प्रतिपाद्यत्वमपि शब्दद्वय प्रतिपाद्यत्वमपि अत्र नास्ति एव इति तत्र समाधानं। तदेव पश्यतु। नित्यैकरस विज्ञप्ति मात्र सत्ताकेषु आत्मसु शाश्वतः अशाश्वतः इति वा न अभिधानं प्रवर्तते। यत्र येषु तत्र यत्र वर्णा न वर्तन्ते विवेकस्तत्र नोच्यते इत्युक्तं खलु। वर्णाः इत्यस्य वर्ण्यन्ते अनेन इति वर्णाः नाम शब्दाः। नाम शब्दैरेव वर्णनं क्रियते खलु। अतः अत्र वर्णशब्देन शब्दाः अभिप्रेयन्ते। यत्र येषु वर्ण्यन्ते यैः अर्थाः ते वर्णाः शब्दाः। ते वर्णाः येषु न प्रवर्तन्ते अभिधातुं प्रकाशयितुं न प्रवर्तन्ते इत्यर्थः। इदमेवेति विवेकः विविक्तता यत्र नित्यः अनित्यः इति नोच्यते। यतो वाचो निवर्तन्ते इति श्रुतेः भवतु। अत्र किमस्ति? यत्र शब्दानामेव प्रवृत्तिर्नास्ति तत्र अयं नित्यः अनित्यः इति कथं प्रतिपादयितुं शक्यते? तत्र शब्दस्य नास्ति एव प्रवेशः। शब्दाभिधानमेव न सम्भवति। अतः तत्र विवेकः न विद्यते। अयं नित्यः अयम् अनित्यः इति विवेकः ब्रह्मण विषये नास्ति। अयं विवेकः कुत्र स्यात्? लोके कथञ्चित् स्यात्, आत्मनि तु नैव सम्भवति। एतादृशविचारः। अग्रे गच्छामः। यथा स्वप्ने द्वयाभासं चित्तं चलति मायया
तथा जाग्रद्वयाभासं चित्तं चलति मायया। यत् पुनर्वाग्गोचरत्वं परमार्थतः अद्वयस्य विज्ञानमात्रस्य तन्मनसः स्पन्दमात्रं न परमार्थतः इत्युक्तार्थौ श्लोकौ। भवतु। एवञ्च वागादीनां आ, आ, वागादीनां गोचरत्वं यदुपलभ्यते तत् चित्तस्पन्दनमात्रं, वस्तुतः वागादिगोचरत्वं किमपि नास्ति, सर्वं मिथ्यैव इति वक्तुम् इदानीं यत्नः। तत्र पश्यतु, यथा स्वप्ने द्वयाभासं चित्तं चलति मायया। मायया चित्तमेव द्वयाभासं सत् चलति। नाम स्वप्ने एक एव चित्तमेव केवलं वर्तते। चित्तमेव केवलं वर्तते चेदपि तत्र बहवः पुरुषाः, बह बहवः पदार्थाः इति बहु दृश्यन्ते खलु। तत्सर्वं कथमागतम् इत्युक्तौ मायया चित्तमेव चलति। मायया चित्तमेव तं तं विषयं पश्यति, तं तं विषयं वदति च। नाम पद तत् पदप्रतिपाद्यत्वं कथञ्चित् अध्यारोपयति। तथा जाग्रद्वयाभासं चित्तं चलति मायया। जाग्रद्वयाभासमपि चित्तचलनमेव, न चित्तचलनातिरिक्तं नास्ति इति तत्र अभिप्रायः। अस्यैव विवरणम् इतोपि सम्यक् भवति द्वितीयश्लोके। अद्वयञ्च द्वयाभासं चित्तं स्वप्ने न संशयः, अद्वयञ्च द्वयाभासं तथा जाग्रन् न संशयः। अद्वयमेव सत् चित्तं यथा द्वितीयवदाभासते द्वैताभासं तथा इति। नाम चित्तम् एकमेव वर्तते, तथापि द्वयाभासं स्वप्ने दृश्यते। तद्वदेव जागृत्कालेपि अद्वितीयमेव चित्तं द्वयाभासं भवति। तदेव पश्यतु, अद्वयञ्च द्वयाभासं चित्तं स्वप्ने न संशयः, अद्वयञ्च द्वयाभासं तथा जाग्रन् न संशयः। अनन्तरं स्वप्नदृक् प्रचरन् स्वप्ने दिक्षु वै दशसु स्थितान् अंडजान स्वेदजान वापि जीवान् पश्यति यान् सदा। स्वप्नदृक् पृथक् पृथक् एव स्वीकुर्मः। श्लोकद्वयमपि यद्यपि मिलितं तथापि भिन्नं भिन्नं स्वीकुर्मः। इतश्च वाग्गोचरस्य अभावः द्वैतस्य। द्वैतस्य इन्द्रियगोचरत्वं वस्तुतः नास्ति इति वक्तव्यम्। इन्द्रियगोचरत्वं नाम प्रमाणगोचरत्वं नास्ति वस्तुतः इति वक्तव्यं। तदर्थं प्रयासः किमस्ति? स्वप्नदृक् प्रचरन् स्वप्ने दिक्षु वै दशसु स्थितान् अंडजान् स्वेदजान् वापि जीवान् पश्यति यान् सदा। नमस्ति खलु। तत्र स्वप्नान् पश्यति इति स्वप्नदृक्। स्वप्नदृक् नाम स्वप्नद्रष्टा जीवः इति। प्रचरन् पर्यटन् स्वप्ने स्वप्नस्थाने दिक्षु वै दशसु स्थितान्, दश दिक्षु विद्यमानान् किमस्ति स्थितान् वर्तमानान् जीवान् प्राणिनः अंडजान् स्वेदजान् वा यान् सदा पश्यति। यद्येवं ततः किं भवतु। अनेन किमस्ति? स्वप्ने विद्यमानः अयं स्वप्नदृक् किं करोति? दशसु दिक्षु सर्वत्र विद्यमानान् विस्तृतान् पदार्थान् सर्वान् अपि पश्यति। पश्यति वा न वा? तत्र अंडजान् स्वेदजान् उद्भिजान् इति सर्वान् पश्यति। तत्र मुख्यतः आत्मनः पश्यति। बहवः आत्मानः सन्ति इति तथा पश्यति नाम तत्र स्वप्ने इति। इदानीं पश्यति चेत् किं स्यात् इति चेत् तत्र अनन्तरश्लोकः उच्यते स्वप्नदृक् चित्तदृश्यास्ते न विद्यन्ते ततः पृथक् तथा तदृश्यमेवेदं स्वप्नदृक् चित्तमिष्यते इति। अयम् अत्र मुख्यः विषयः, प्रतिपादनीयः विषयः। पश्यतु किमस्ति? अंडजान् तत्र
स्वप्नदृशः चित्तं स्वप्नदृक् चित्तं स्वप्नदृक् चित्तम् इत्युक्तौ स्वप्नदृक् सम्बन्धि चित्तं तेन दृश्याः ते जीवाः ततस्तस्मात् स्वप्नदृक् चित्तात् पृथक् न विद्यन्ते न सन्ति इत्यर्थः किमस्ति इदानीं स्वप्नदृक् चित्तदृश्याः सर्वेपि जीवाः स्वप्ने दृश्यमानाः जीवाः सर्वेपि स्वप्नदृक् चित्तदृश्याः स्वप्नदृशः यच्चित्तं तद्दृश्याः सर्वेपि आत्मानः खलु एवञ्च स्वप्नदृक् चित्तदृश्यत्वात् ते सर्वेपि चित्तात् पृथक् न सन्ति इत्यर्थः आगतः भवतु चित्तदृश्यत्वात् चित्तात् पृथक् न सन्ति ते सर्वेपि जीवाः इत्येतावत् पर्यन्तम् उक्तम् अनन्तरं पश्यतु तथा तदपि स्वप्नदृक् चित्तं तद्दृश्यमेव तत् पश्यतु तथा तद्दृश्यमेवेदं स्वप्नदृक् चित्तमिष्यते स्वप्नदृक् चित्तमपि तद्दृश्यं नाम तस्य नाम स्वप्नदृशः दृश्यं नाम अतिरिक्तं सर्वमपि चित्तदृश्यं चित्तं च स्वप्नदृक् दृश्यम् अतः इदं चित्तं स्वप्नदृक् व्यतिरेकेण न तिष्ठति यथा चित्तदृश्याः सर्वेपि चित्तव्यतिरेकेण न भवन्ति तथा चित्तमपि स्वप्नदृक् दृश्यत्वात् स्वप्नदृक् व्यतिरेकेण चित्तं नाम न भविष्यति इति स्वप्नदृक् स्वरूपमेव इति अन्ततो गत्वा अभिप्रायः तदेव तथा तदपि स्वप्नदृक् चित्तमिदं तद्दृश्यमेव तेन स्वप्नदृशा दृश्यं तद्दृश्यं भवति अतः स्वप्नदृक् व्यतिरेकेण चित्तं नाम नास्ति स्वप्नदृक् व्यतिरेकेण स्वप्नदृक् नाम स्वप्नद्रष्टा यः वर्तते तदतिरेकेण चित्तमपि नास्ति भवतु चरन् जागरिते चरन् जागरिते जाग्रत् दिक्षु वै दशसु स्थितान् अंडजान् स्वेदजान् वापि जीवान् पश्यति यान् सदा जाग्रत् चित्तेक्षणीयास्ते न विद्यन्ते ततः पृथक् तथा तद्दृश्यमेवेदं जागृत जागृतश्चित्तमिष्यते अत्र पश्यतु जागृतः दृश्याः जीवाः तच्चित्त अव्यतिरिक्ताः चित्तेक्षणीयत्वात् स्वप्नदृक् चित्तेक्षणीय जीववत् तच्च जीवेक्षणात्मकं चित्तं द्रष्टुरव्यतिरिक्तं द्रष्टृदृश्यत्वात् स्वप्नचित्तवत् उक्तार्थमन्यत् भवतु तत्र किमस्ति एतावत्पर्यन्तं स्वप्नविषये चिन्तितं खलु स्वप्ने दृश्यमानाः जीवाः चित्तदृश्यत्वात् चित्तव्यतिरिक्ताः न सन्ति तदपि चित्तं द्रष्टृव्यतिरिक्तं नास्ति इति तदेव इदानीम् अत्रापि योजयति आचार्यः पश्यतु चरन् जागरिते जाग्रत् दिक्षु वै दशसु स्थितान् अंडजान् स्वेदजान् वापि जीवान् पश्यति यान् सदा अयं जागृत् पुरुषः किं करोति जागरिते दशसु दिक्षु स्थितान् सर्वानपि जीवान् अंडजान् स्वेदजान् वा सर्वान् जीवविशेषान् सदा पश्यति खलु जाग्रत् चित्तेक्षणीयास्ते न विद्यन्ते ततः पृथक् जाग्रत् सम्बन्धी यच्चित्तं तच्चित्तेक्षणीयाः सर्वे जीवाः चित्तेक्षणीयाः चित्तदृश्याः चित्तदृश्यत्वे सति पूर्वं किम् उक्तं स्वप्ने चित्तदृश्यत्वात् चित्तव्यतिरेकेण न सन्ति इति एवम् अत्रापि जाग्रत् जीवाः अपि चित्तव्यतिरेकेण न सन्ति तथा तद्दृश्यमेवेदं जाग्रच्चित्तमिष्यते जाग्रतश्चित्तमिष्यते एवञ्च चित्तदृश्यत्वात् सर्वे जीवाः यथा चित्तस्वरूपाः तर्हि तच्चित्तमपि द्रष्टृदृश्यं नाम जाग्रद्द्रष्टा यः वर्तते तद्दृश्यम् इति कृत्वा तच्चित्तं द्रष्टृव्यतिरिक्तं नास्ति इति पूर्वोक्तरीत्या सर्वम् अत्र योजितं सर्वांशः अवगतः इत्येव मन्ये अग्रे गच्छामि
उभे ह्यन्योन्य दृश्येते किं तदस्ति इति चोच्यते लक्षणाशून्यमुभयं तन्मते नैव गृह्यते भवतु इदानीं चित्तं वा तद्दृश्यं वा उभयमपि नास्ति इति प्रतिपादयितुं किञ्चित् एवं वदन्ति तत् पश्यतु जीवचित्ते उभे चित्तचैत्येते अन्योन्य दृश्ये इतरेतरगम्ये जीवाः इत्युक्तौ द्रष्टृव्यतिरिक्ताः जीवाः इदानीम् अहमस्मि खलु अहं द्रष्टा मद्व्यतिरिक्ताः सर्वेपि जीवाः मम चित्तदृश्याः आं वा न वा सर्वैरपि एवमेव चिन्तनीयं यः साधकः वर्तते सः किं चिन्तनीयः इत्युक्तौ अहं द्रष्टा मम किञ्चित् चित्त सर्वमपि चित्तदृश्यं नाम सर्वे जीवाः चित्तदृश्याः एते चित्तदृश्याः जीवाः चित्तव्यतिरेकेण न सन्ति इदमपि मम चित्तं मद्व्यतिरिक्तं नास्ति इति रीत्या आगन्तव्यं खलु तत्र ये जीवाः सन्ति चित्तदृश्याः ते जीवाः एवं चित्तम् एतदुभयमपि किमस्ति अन्योन्यदृश्ये चित्तजीवादयः अन्योन्यदृश्याः नाम जीवकोटिः चित्तम् इति द्वयं भवतु जीवकोटिः चित्तम् इत्युभयं परस्परदृश्यम् अन्योन्यदृश्ये इतरेतरगम्ये जीवादि विषयापेक्षं हि चित्तं नाम भवति नाम इदानीं चित्तस्य किमपेक्षितं जीवादेः विषयस्य अपेक्षा वर्तते चित्तस्य विषयः कः जीवः नाम अन्ये जीवाः ये दृश्यन्ते जीवाः ते चित्तस्य विषयाः एवञ्च विषयीभूतमिदं चित्तं विषयमपेक्षते खलु चित्तं निर्विषयं न तिष्ठति चित्तं नाम ज्ञानमिति ज्ञानं वा ज्ञानजनकं चित्त मनः इति वा उभयं मिलित्वा व्यवहारः विज्ञानवादी बौद्ध मतानुसारेण ईषत् चिन्त्यते खलु अतः एवम् आगच्छति तेषां स्पर्शः आगच्छति चित्तं नाम विज्ञानमिति वा भवतु अथवा तज्जनकं मनः इति वा भवतु यत्किञ्चित् एवञ्च इदं सविषयिकत्वादेव तस्य विषयापेक्षा वर्तते तदेव वदति जीवादि विषयापेक्षं हि चित्तं नाम भवति चित्तापेक्षं हि जीवादि दृश्यं एवञ्च जीवादीनां दृश्यत्वम् अपेक्षते चेत् तद्दर्शकं किञ्चित् अपेक्षितं खलु विषयत्वम् अपेक्षते चेत् विषयी कश्चन अपेक्षते विषयिणः अपि विषयापेक्षा वर्तते एवञ्च परस्परापेक्षा वर्तते तयोः चित्तजीवयोः अतः ते अन्योन्यदृश्ये तस्मात् न किञ्चिदस्ति इति च उच्यते चित्तं वा चित्तेक्षणीयं वा परस्परापेक्षितत्वादेव किमपि वस्तुतः नास्ति चित्तं वा चित्तदृश्यं वा किमपि वस्तुतः नास्ति इतोपि उच्यते तस्मात् न किञ्चिदस्ति इति च उच्यते चित्तं वा चित्तेक्षणीयं वा किं तदस्ति इति विवेकिना उच्यते न हि स्वप्ने हस्तिचित्तं वा विद्यते तथेहापि विवेकिनाम् इत्यभिप्रायः स्वप्ने पश्यतु स्वप्ने चित्तदृश्यं हस्ति वा नाम द्रष्टा चित्तं वा नास्ति न भवति खलु नास्ति वस्तुतत्वं नास्ति तद्वदेव प्रकृतेपि इति चिन्तनीयं कथं लक्षणाशून्यत्वात् लक्षणाशून्यम् उभयं तन्मते नैव गृह्यते लक्षणाशून्यत्वं नाम किम् इति इदानीं ज्ञातव्यं लक्ष्यते अनया इति लक्षणा प्रमाणशून्यम् उभयं चित्तं चैत्यं द्वयं यतः तन्मते नैव तच्चित्ततया गृह्यते भवति अनयोः अस्तित्वे प्रमाणं किमपि नास्ति चित्तं वा चित्तदृश्यं वा परमार्थतः अस्ति इति वक्तुं प्रमाणं किमपि नास्ति प्रमाणाभावः एव लक्षणशून्यत्वम् इत्युच्यते लक्षणाशून्यं नाम प्रमाणरहितम् इत्यर्थः प्रमाणरहितत्वादेव चित्तं वा चैत्यं वा नास्ति इति वक्तव्यम् अत्र चैत्यं नाम चित्तदृश्यम् इति चित्तदृश्यस्य चैत्यम् इति नाम जीवकोटिः अत्र जीवविषये चिन्ता खलु चित्तेन दृश्यन्ते जीवाः इति ते सर्वेपि चैत्याः
सद्यः सद्यः च इत्यपदार्थस्य अयमर्थः चित्तदृश्याः इति भवतु। यतः तन्मते न हि घटमतिं प्रत्याख्याय घटो गृह्यते नापि घटं प्रत्याख्याय घटमतिः न हि तत्र प्रमाणप्रमेयभेदः शक्यते कल्पयितुं तुल्यम् इत्यभिप्रायः। तत्र एवमस्ति, चित्तं नाम घटमतिः, तदेव उक्तं खलु। चित्तं नाम विज्ञानवादि बौद्धानुसारेण विज्ञानम् इत्यपि गृह्यते अत्र ज्ञानम् इति। चित्तं नाम ज्ञानं, ज्ञानं प्रत्याख्याय केवलं घटमात्रस्य ग्रहणं सम्भवति वा? नाम ज्ञानं नास्ति, ज्ञानं मास्तु मम, घटं तु गृह्णामि इति सम्भवति वा? घटग्रहणमेव ज्ञानेन भवति। भवतु एवमेव मम ज्ञानमस्तु, घटादिविषयो मास्तु इत्युक्तौ लौकिकं ज्ञानं नाम वृत्तिरूपं ज्ञानमिदं। वृत्तिरूपं ज्ञानं तु घटं प्रत्याख्याय वक्तुं न शक्यते, सविषयकत्वं वक्तव्यं तत्, तस्य सविषयकत्वं वक्तव्यम्। एवञ्च परस्परप्रत्याख्याने किमपि नावशिष्यते इति कृत्वा इदं प्रमाणशून्यं, प्रमाणशून्यत्वादेव इदं वस्तुतः नास्ति इत्यवगन्तव्यम्। भवतु, अग्रे पश्यामः। अत्र श्लोकत्रयं मिलित्वा समूहार्थः एकः भवति, तत् तथैव पश्यामः। यथा स्वप्नमयो जीवः जायते म्रियतेऽपि च तथा जीवा अमी सर्वे भवन्ति न भवन्ति च। यथा मायामयो जीवः जायते म्रियतेऽपि च तथा जीवा अमी सर्वे भवन्ति न भवन्ति च। यथा निर्मितिको जीवः जायते म्रियतेऽपि च तथा जीवा अमी सर्वे भवन्ति न भवन्ति च। मिलित्वा एकैव अर्थः, नाम दृष्टान्तं प्रदर्श्य दार्ष्टान्तिके योजयन्ति। तत्र प्रथमः दृष्टान्तः सम्यक् एव अवगम्यते। यथा स्वप्नमयो जीवः जायते म्रियते, स्वप्ने कश्चन जीवः स्वप्नमयः नाम मिथ्याभूतः इति ज्ञापयितुं स्वप्नमयः इति, स्वप्नमयः जीवः जायते म्रियते च, तथापि तद्वास्तवं वा? नास्ति खलु। तथा अयं जाग्रज्जीवाः अपि भवन्ति न भवन्ति च, म्रियन्ते न म्रियन्ते, उभयमपि सम्भवति। नाम मायामयत्वात् इति, वस्तुतः तेषां जन्मादिकं नास्ति इति वक्तुं प्रयासम्। यथा मायामयो जीवः जायते म्रियतेऽपि च तथा जीवा अमी सर्वे भवन्ति न भवन्ति। अत्रापि यथा मायामयः नाम मायाविना सृष्टः जीवः सः जायते म्रियते। कदाचित् मायाविना कश्चन जीवः सृज्यते, सः जीवः स्वयमेव स्वशिरसः खण्डनं कृत्वा मृतो भवति। जायते म्रियते च मायामयः, तद्वत् अयं जागृज्जीवोऽपि भविष्यति। नाम काल्पनिकं तस्य उत्पत्तिविनाशादिकम् इति। एवं निर्मितिकः नाम निर्माणम् अस्य वर्तते, किञ्चित् निमित्तवशात् जायते इति तत्र धर्माः केचन अभिप्रेताः। तत्र पश्यतु, मायामयः मायाविना यः कृतः निर्मितकः मंत्रौषध्यादिभिः निष्पादितः। स्वप्नमाया निर्मितिका अंडजादयः जीवाः यथा जायन्ते म्रियन्ते च यथा मनुष्यादि लक्षण अविद्यमाना एव चित्तविकल्पन मात्रा इत्यर्थः। एवञ्च सर्वेपि कीदृशाः सन्ति? स्वप्ननिर्मितिकः स्वप्नेन मायया निर्मितः जीवः अयं सः जायते म्रियते, तथा अमी सर्वे जायन्ते म्रियन्ते च इति वक्तव्यम्। नाम तेषां जातिर्वा मरणं वा सत्यं नास्ति इत्यत्रैव तात्पर्यम्। अवगतं खलु? नाम अत्र अन्ये जीवाः, नाम अत्र एवं स्थितिर्वर्तते, अन्ये ये जीवाः नाम जीवाः इत्युक्तौ मनुष्यशरीराणि, तेषां मनुष्यशरीराणां स्वप्नादिषु यथा कल्पितत्वं
तथैव अत्रापि जाग्रत् प्रपञ्चे अपि कल्पितत्वं वर्तते। अत एव तेषां जन्म वा मरणं वा किमपि वस्तुतः नास्ति, किन्तु लोके दृश्यते। शरीरादिकं जायते, म्रियन्ते च इति स्वप्नवदेव अत्र दृश्यते, न तु नूतनं किमपि वर्तते इत्यभिप्रायः। अग्रे गच्छामि। आम्। पृच्छतु। न आचार्य, प्रश्नः नास्ति। प्रश्नः कोऽपि नास्ति खलु? अग्रे गच्छामि। आम्। न कश्चित् जायते जीवः सम्भवोऽस्य न विद्यते, एतत् तदुत्तमं सत्यं यत्र किञ्चिन् न जायते। सम्यक्। अत्र अन्तिमः नाम सर्वं विचारं कृत्वा तत्र सिद्धान्तः कः इति वक्तव्यं खलु। अत्र उच्यते न कश्चित् जायते जीवः सम्भवोऽस्य न विद्यते। न कोऽपि जीवः जायते, तस्य सम्भवः प्रसक्तिरेव नास्ति। एतत् तदुत्तमं सर्वं यत्र किञ्चिन्न जायते, यत्र यस्मिन् न किञ्चित् जायते तदेव उत्तमं सत्यम् इति। तदेव तत्र पश्यतु। व्यवहारसत्यविषये जीवानां जन्ममरणादिः स्वप्नादिवत् इत्युक्तं पूर्वं खलु। उत्तमं तु परमार्थसत्यं न कश्चित् जायते जीवः उक्तार्थमन्यत्। नाम व्यवहारदृष्ट्या सर्वे जीवाः जायन्ते म्रियन्ते च इत्युक्तं। परमार्थदृष्ट्या तु न कस्यापि जातिः कस्यापि मरणम्, इदमेव उत्तमं सत्यम्। अनन्तरं गच्छामि। तत्र किमस्ति? चित्तस्पन्दितमेवेदं ग्राह्यग्राहकवद्वयं चित्तं निर्विषयं नित्यम् असङ्गस्तेन कीर्तितम्। सर्वं ग्राह्यग्राहकवत् चित्तस्पन्दितमेव द्वयं। नाम किमस्ति? ग्राह्यग्राहकवत् चित्तम् इति। ग्राह्यं ग्राहकञ्च किं वर्तते? चित्तमेव। अतएव ग्राह्यग्राहकवत् नाम ग्राह्यत्वग्राहकत्ववत् इति वक्तव्ये। ग्राह्यग्राहकवत् इत्युच्यते। ग्राह्यं ग्राहकम् उभयमपि चित्तमेव। तादृशचित्तस्पन्दितमेव द्वयं चित्तं परमार्थतः आत्मैव इति निर्विषयं तेन निर्विषयत्वेन नित्यमसङ्गं कीर्तितम्। असङ्गो ह्ययं पुरुषः इति श्रुतेः। सविषयस्य हि विषयसङ्गः निर्विषयत्वात् चित्तम् असङ्गम् इत्यर्थः। तत्र किमस्ति? वस्तुतः सर्वं चित्तस्पन्दितं नाम चित्तव्यतिरिक्तं किमपि नास्ति। ग्राह्यं ग्राहकम् उभयमपि चित्तमेव इत्युक्तम्। एवञ्च चित्तव्यतिरिक्तस्य अन्यस्य अभावात् इदं चित्तं निर्विषयकम्। अवगतं? विषयः वक्तव्यश्चेत् अन्यः कश्चन भवेत्, अन्यः कोऽपि नास्ति विषयः वक्तुम्। एवञ्च चित्तमिदं ज्ञानं निर्विषयं, निर्विषयत्वादेव अस्य असङ्गत्वम्। असङ्गो ह्ययं पुरुषः इत्युक्तरीत्या विषये सङ्गे सति नाम विषये सति नाम सविषयकत्वं वर्तते चेत् विषयसङ्गः वक्तव्यः। अत्र सविषयकत्वमेव नास्ति विषयाभावात्, अतः अस्य निस्सङ्गत्वमपि उपपद्यते, असङ्गत्वम्। चित्तं निर्विषयं नित्यम् असङ्गः। चित्तस्य निर्विषयत्वादेव नित्यम् असङ्गस्तेन कीर्तितं। तेन असङ्गः कीर्त्यते, असङ्गः इति कीर्त्यते। अग्रे गच्छामि। आचार्य एतावत् भवतु। अत्र स्थापयामो वा? भवतु एतावत्। भवतु। इतोपि श्लोकत्रयं नाम 75 स्थापयामि। तदा श्वः अपि अस्माभिः कृत्वा श्वः समापयितुं शक्यते इति मन्ये। मास्तु कक्ष्यार्थं कक्ष्यान्तरमस्ति वा? कुत्रचित् गन्तव्यं वा? न भवतु आचार्य। अत्र 75 कृत्वा स्थापयामि। तदा पुनः इतोपि 25 अवशिष्यते खलु, तत् श्वः द्रष्टुं शक्यते। सुलभम् अस्ति खलु, अतः एवं वदन् अस्मि। अवगम्यते खलु? कुत्रापि अवगम्यते, सुलभमस्ति, अतः शीघ्रं गच्छति इति। योऽस्ति कल्पितसंवृत्त्या परमार्थेन नास्त्यसौ। योऽस्ति कल्पितसंवृत्त्या परमार्थेन नास्त्यसौ।
परतन्त्राभिसंवृत्या स्यान्नास्ति परमार्थतः। ननु निर्विषयत्वेन चेत् असङ्गत्वं चित्तस्य न निस्सङ्गता भवति। यस्मात् यस्मात् भवतु। किमस्ति अत्र शङ्का आगता इदानीं। ज्ञानस्य निर्विषयत्वम् उक्त्वा तस्य असङ्गत्वम् उक्तं। निर्विषयत्वमेव न सम्भवति। कुतः निर्विषयत्वं न सम्भवति? विषयाणां सत्त्वात्। शास्ता शास्त्रं शिष्यः इत्येवमादेः विषयस्य विद्यमानत्वात्। विषयस्य विद्यमानत्वात् निर्विषयत्वं वक्तुं न शक्यते। निर्विषयत्वाभावाच्च तस्य निस्सङ्गत्वमपि न सम्भवति। चेत् नैष दोषः। कस्मात् इत्युक्तौ यः पदार्थः शास्त्रादिर्विद्यते सः कल्पितसंवृत्त्या कल्पिता च सा परमार्थप्रतिपत्त्युपायत्वेन संवृत्तिश्च सा तया यः अस्ति परमार्थेन नास्त्यसौ न विद्यते। किमुच्यते तत्र? योऽस्ति सः कल्पितसंवृत्त्या वर्तते, परमार्थेन नास्त्यसौ। अवगतम्? शिष्यः शास्त्रं शास्ता इत्यादि भेदाः ये दृश्यन्ते लोके ते संवृत्त्या कल्पिताः। संवृत्त्या कल्पितत्वादेव परमार्थेन नास्त्यसौ। अयं भेदः परमार्थेन नास्ति। कोऽपि विषयः नास्ति परमार्थेन। न विद्यते। ज्ञाते द्वैतं न विद्यते इत्युक्तं पूर्वमेव। नाम प्रथमप्रकरणे ज्ञाते द्वैतं न विद्यते, ज्ञाने सति द्वैतं नावशिष्यते। यत्र तस्य सर्वमात्मैवाभूत् तत् केन कं पश्येदिति रीत्या। परतन्त्राभिसंवृत्त्या स्यान्नास्ति परमार्थतः। यश्च परतन्त्राभिसंवृत्त्या परशास्त्रव्यवहारेण स्यात् पदार्थः सः परमार्थतः निरूप्यमाणः नास्त्येव। तेन युक्तम् असङ्गं तेन कीर्तितम् इति भवति। इदानीं परशास्त्रेषु शास्त्रान्तरेषु सप्तपदार्थाः सन्ति, अथवा एते पदार्थाः पञ्चविंशतिभावाः तत्त्वानि इत्यादिकम् उच्यते खलु। किञ्च परशास्त्रप्रसिद्धाः ये पदार्थाः सन्ति तेषां स्वरूपनिरूपणावसरे ते वस्तुतः न सन्ति। संवृत्तिमात्रसत्यत्वं तेषां परमार्थेन ते न सन्ति इत्येव पर्योस्यति अग्रे सम्यक् निरूप्यमाणे। एवञ्च द्वितीयस्य विषयस्य अभावात् ज्ञानं निर्विषयकं निर्विषयकत्वादेव तदसङ्गम्। अतः पूर्वोक्तं साध्वेव इति तत्र निरूपितम् भवतु। अग्रे गच्छामः। अतः कल्पितसंवृत्त्या परमार्थेन नाप्यजः परतन्त्राभिनिष्पत्त्या संवृत्त्या जायते तु सः। ननु शास्त्रादीनां संवृत्तित्वे अजः इतीयमपि कल्पना संवृत्तिः स्यात्। सत्यमेवं। भवतु अत्र शङ्का आगच्छति। शास्त्रादीनां सर्वेषामपि संवृत्तिसत्यत्वं वस्तुतः तेषां सत्यत्वं नास्ति इत्युक्तं। शास्त्रादीनां शास्त्रं नाम वेदः। वेदस्यैव शास्त्रत्वं। शास्ति इति शास्त्रं, धर्माधर्मादिकं शास्ति इति शास्त्रं वेदः। एवञ्च वेदस्य तदन्तर्गतस्य वेदान्तस्य सर्वस्यापि इदानीं संवृत्तिसत्यत्वम् उक्तं। नाम आविद्यकत्वं, वास्तवं सत्यत्वं नास्ति तेषाम् इति। तर्हि तत्प्रतिपाद्य अजादिशब्दाः अपि कल्पिताः एव स्युः इति चेत् सत्यम् अङ्गीक्रियते, इष्टापत्तिः इति। तदेव वदति। ननु शास्त्रादीनां संवृत्तित्वे अजः इतीयमपि कल्पना संवृत्तिः स्यात्। सत्यमेवं। शास्त्रादिकल्पितसंवृत्त्यैव अजः इत्युच्यते। अजः इति नामापि कल्पितसंवृत्त्यैव परमार्थेन नाप्यजः अयम्। यस्मात् परतन्त्राभिनिष्पत्त्या परशास्त्रसिद्धम् अपेक्ष्य यः अजः इत्युक्तः सः संवृत्त्या जायते। नाम परशास्त्रेषु अजः इत्यादि नाम स्थापितमिति कृत्वा
तदादाय केवलम् उच्यते अन्यत्र अजप्रसिद्ध्या अत्र अजः इति नाम कल्प्यते। वस्तुतः अजः इति शब्द एव नापेक्षितम्। इदानीं तत्र इदमस्ति, किञ्चित् जायते किञ्चित् न जायते इत्युक्तौ इदं जायमानम् इदम् अजम् इति वक्तव्यम्। द्वितीयं किमपि नास्ति चेत् अस्य अजमिति वा ब्रह्म इति वा नाम कुतः स्यात्? द्वितीयस्यैव अभावात् एकस्यैव विद्यमानत्वे तस्य नाम किं, कुतः? नापेक्षितं खलु। अतः सर्वे कल्पिताः एव। अतः अजः इति इयमपि कल्पना परमार्थविषये नैव क्रमते इति। आम्। अभूताभिनिवेशोऽस्ति द्वयं तत्र न विद्यते। द्वयाभावं स बुद्ध्वैव निर्निमित्तो न जायते इति। यस्मात् असद्विषयः तस्मात् असत्यभूते द्वैते अभिनिवेशः अस्ति केवलम् अभिनिवेश एव आग्रहमात्रं, द्वयं तत्र न विद्यते। किमस्ति? अभूताभिनिवेशोऽस्ति द्वयं तत्र न विद्यते। अभूते अभिनिवेशमात्रं वर्तते। अभूतं नाम न भूतम् अभूतं, कदाचिदपि न जातम् अविद्यमानम् इत्यर्थः। द्वैतं नास्ति, अभूते अविद्यमाने तस्मिन् अभिनिवेशमात्रं, दृष्टिमात्रं वर्तते, नाम अस्माकं भ्रममात्रं वर्तते, तत्र विषयो नास्ति। अभूताभिनिवेशोऽस्ति, अभूतविषयक अभिनिवेशः भ्रममात्रं वर्तते, द्वयं तत्र न विद्यते। द्वयाभावं स बुद्ध्वैव निर्निमित्तो न जायते, द्वयं तत्र न विद्यते। मिथ्याभिनिवेशमात्रञ्च जन्मनः कारणं, यस्मात् तस्मात् द्वयाभावं बुद्ध्वा निर्निमित्तः निवृत्तमिथ्याद्वयाभिनिवेशः सः न जायते। पूर्वम् उक्तं खलु, यावत्पर्यन्तम् आग्रहः भवति धर्माधर्मविषये, मम धर्माधर्मादिकं वर्तते, एतेषां नाम अनयोः पुण्यपापयोः फलं जन्मान्तरे भोक्तव्यम् इति यदा आग्रहः, तदा आग्रहवशात् जायते सः। इदानीं द्वयं नास्ति, केवलं नाम द्वितीयः प्रपञ्चः कोऽपि नास्ति, धर्माधर्मादिकं किमपि नास्ति, मम आग्रहमात्रं भ्रममात्रम् इदं सर्वम् इति यदा जानाति, नाम द्वयाभावं यदा सः ज्ञातुं प्रभवति, द्वितीयाभावम् अद्वैतदर्शनेन, तदा किं भवति? निर्निमित्तः। तदा निर्निमित्तः सन् अयं न जायते, अस्य पुण्यापुण्यादिकं किमपि नावशिष्यते, सर्वं ज्ञानेन दग्धं भवति। दग्धत्वात्, दग्धबीजत्वात् अस्य पुनः जन्म न विद्यते, पुनः न जायते अयम्। जन्मनिमित्तानां धर्मादीनाम् अभावात् नैव जायते। इदं सर्वम् अवगतमित्येव मन्ये। अत्र स्थापयामः। भवतु।